नमस्कार मित्राणि, शुभसन्ध्या। अद्य वयं संस्कृतव्याकरणसन्दर्भे एकस्य प्रश्नपत्रस्य अभ्यासं कुर्मः। अत्र प्रायतः 50 प्रश्नाः सन्ति। प्रायः एते प्रश्नाः OSCT परीक्षासु अपि आसन्। पुनश्च एते प्रश्नाः अपि अत्यन्तं महत्त्वपूर्णाः भवन्ति CBT परीक्षानिमित्तम्। अतः अद्य वयम् एतेषु विषयेषु चर्चां कुर्मः। अद्य सायंकाले भवन्तः संस्कृत कीनोट् अष्टवादने द्रष्टुम् अर्हन्ति। इदानीमपि लिङ्क् तत्र उद्घाटितम् अस्ति, रिमैण्ड् मध्ये स्थापयन्तु। अष्टवादने संस्कृत कीनोट् पश्यन्तु। तत्र संस्कृतशिक्षायाः महत्त्वम्, उद्देश्यं, पुनश्च पद्धतीनां विषये, शिक्षणकौशलानां विषये, पुनश्च व्याकरण, संस्कृतसाहित्य, इतिहासः सर्वेषु विषयेषु तत्र सूक्ष्मरूपेण वर्णितः अस्ति। यदि भवन्तः पूर्वमपि सम्यक् रूपेण अध्ययनं न कृतवन्तः, इदानीम् अपि एतद् यदि सम्यक् रूपेण अन्तिमपर्यन्तं पश्यन्ति तर्हि अवश्यं परीक्षासु उत्तीर्णाः भवितुम् अर्हन्ति। तर्हि इदानीं वयम् अस्माकं विषयं प्रति आगच्छामः। परीक्षासु अस्माकं पाठ्यक्रमे व्याकरणस्य के अंशाः सन्ति एकवारं तद् वदामि। अत्र व्याकरणसन्दर्भे अर्थात् स्त्रीप्रत्ययात् प्रश्नाः आगच्छन्ति, प्रकृतिप्रत्ययात् अपि प्रश्नाः भवन्ति, कारकसन्दर्भात् अपि प्रश्नाः भवितुम् अर्हन्ति, पुनश्च णत्वविधि सत्त्वविधि सन्दर्भे अपि प्रश्नाः आगच्छन्ति, विशेष्य विशेषणसन्दर्भात् अपि प्रश्नाः आगच्छन्ति, पुनश्च शब्दरूप धातुरूप विषयः अपि पृच्छति, पुनश्च परिभाषाप्रकरणात् वर्णप्रकरणात् अपि प्रश्नाः भवन्ति। अतः प्रायतः अत्र सरलाः विषयाः सन्ति, तथा कठिनाः विषयाः न सन्ति। तथापि बहूनां कश्चन निवेदनम् आसीत् एव। बहुजनाः उक्तवन्तः कामेण्ट् मध्ये, एकवारं व्याकरणसम्बन्धे वीडियो आनयन्तु, अभ्यासपत्रम् आनयन्तु। अतः तेषां कृते अद्य वयम् एतद् अभ्यासपत्रम् आनीतवन्तः। ये केपि इदानीम् उपस्थिताः सन्ति, भवन्तः सर्वे अपि एतद् अभ्यासं कर्तुम् अर्हन्ति। प्रारम्भिकसमये प्रत्ययसन्दर्भात् एव अस्ति। अधिकाधिकप्रश्नाः अपि OSCT मध्ये प्रत्ययसन्दर्भात् अपि आसन्। अतः प्रारम्भिकसमये प्रत्ययसन्दर्भात् एव अस्ति। प्रश्नः अस्ति, घृत्वा इत्यत्र कः प्रत्ययः प्रयुक्तः? घृत्वा इत्यत्र अस्ति शब्दः एकः, अत्र कः प्रत्ययः प्रयोगः भवति? सरलः प्रश्नः अस्ति एव। त्वा प्रत्ययः, त प्रत्ययः तु न भवति, सानच् प्रत्ययः नास्ति, तव तु प्रत्ययः अपि न भवति। सरलः प्रश्नाः सन्ति। अतः अस्य विषये अहम् अत्र विस्तृतरूपेण चर्चां न करोमि। यदि कुत्रचित् संशयः भवति चेत् भवन्तः अत्र कामेण्ट् बाक्स् मध्ये लेखितुम् अर्हन्ति। शयनं पदे प्रकृतिप्रत्ययौ एकं पदम् अस्ति शयनम् इति। अत्र किं प्रकृति अर्थात् मूलधातुः किम् अस्ति, पुनश्च प्रत्ययः किम् अस्ति इति प्रश्नः अस्ति। सै प्लस् अच्, सि प्लस् णिनि, शो प्लस् इन्, पुनश्च सिङ् प्लस् ल्यूट्। अत्र समुचितविकल्पः भवति सिङ् प्लस् ल्यूट्। शयनम् अर्थात् शयनमेव, सिङ् धातु पुनश्च ल्यूट् प्रत्यय उभयोः योगेन शयनम् इति पदं निष्पन्नं भवति। अग्रिमः प्रश्नः, शिष्यः इत्यस्मिन् पदे प्रत्ययः अस्ति। शिष्य इति एकः प्रत्ययः अस्ति, अत्र पदमस्ति। तत्र कः प्रत्ययः? यत्, ल्यप्, अण्यत्, क्यप्। सरलाः प्रश्नाः सन्ति एव। बहुजनाः उत्तरमपि लिखन्ति। ये जानन्ति लिखन्तु एव। शिष्य इत्यस्मिन् पदे प्रत्ययः भवति, शिष्य इत्यस्मिन् पदे प्रत्ययः भवति क्यप् प्रत्ययः भवति। अत्र क्यप् इति प्रत्ययः भवति। अग्रे गच्छामः। नम् प्लस् तुमुन् प्रकृतियुक्तं पदं किम्? नम् प्लस् तुमुन् प्रकृतिप्रत्यययुक्तं पदं किम्? नमितुं, नमित्वा, नन्तुं, नमनीय। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये तु लिखन्ति एव। ये न जानन्ति तेषां कृते अहं सामान्यतः अत्र वदामि। नम् प्लस् तु नमितुम् इति न भवति, अत्र त्वा प्रत्ययस्य प्रयोगः भवति। नम् प्लस् तुं नन्तुम् इति सिद्धं भवति। नम् प्लस् अन्य नमनीय इति भवति, अतः अत्र अन्यर् प्रत्ययस्य प्रयोगः भवति। अग्रे पश्यामः। विज्ञाय पदे प्रत्ययः अस्ति। एकं पदम् अस्ति विज्ञाय। अत्र कः प्रत्ययः वर्तते? णिच् प्रत्ययः, ल्यप् प्रत्ययः, अण्यत् प्रत्ययः, यत् प्रत्ययः। उत्तरं ये जानन्ति लिखन्तु कामेण्ट् बाक्स् मध्ये एव। विज्ञाय पदे अत्र प्रत्ययः भवति ल्यप् प्रत्ययः। वि प्लस् ज्ञा धातु प्लस् ल्यप् प्रत्ययः विज्ञाय। यत्र उपसर्गस्य प्रयोगः भवति तत्र प्रायः ल्यप् प्रत्ययस्य प्रयोगः भवति। अग्रे ह्रस्वस्वरस्य उच्चारणकालः। ह्रस्वस्वरं जानीमः वयं। ह्रस्वस्वरस्य उच्चारणकालः कः इति अत्र प्रश्नः अस्ति। एकमात्रकालः, द्विमात्रकालः, त्रिमात्रकालः, चतुर्मात्रकालः इति प्रश्नः अस्ति। ह्रस्वस्वरस्य उच्चारणकालः भवति एकमात्रकालः। ह्रस्वस्वरं यदा वयं वदामः तदा एकः क्षणस्य एव आवश्यकता भवति। दीर्घस्वरस्य द्विमात्रकालः, प्लुतवर्णस्य कालत्रयम् अर्थात् क्षणत्रयम् इति आगच्छति इति वर्णप्रकरणे वर्णितः भवति। हर्षस्वरस्य एकमात्रः, दीर्घस्वरस्य द्विमात्रिक, प्लुतवर्णस्य त्रिमात्रिककालः।
अग्रिमः प्रश्नः चतुर्नपुंसकलिङ्गे प्रथमायं किं भवति? चतुर्शब्दस्य नपुंसकलिङ्ग प्रथमा विभक्त्यां किं भवति? चत्वारि, चत्वारः, चतस्रः, चतुर्णां। स्पष्टतां करोमि, चत्वारि इति एव अत्र शुद्धं भवति, चत्वारः अस्ति पुल्लिङ्गे, चतस्रः भवति स्त्रीलिङ्गे। एतस्य एव षष्ठीविभक्तिबहुवचनं भवति चतुर्णाम् इति। अस्तु अग्रे गच्छामः। बहु सरलाः प्रश्नाः सन्ति, अधिकं चर्चामपि अत्र न करोमि। मृग प्लस् इन् किं भवति? मृग प्लस् इन् एतयोः मेलनेन किं भवति? सन्धिसन्दर्भात् प्रश्नः अस्ति। मृग प्लस् इनः मृगेण वा मृगान्, मृगेण वा मृग इन्। सम्यक् उत्तरं ये जानन्ति ते तु लिखन्ति एव, अत्र सम्यक् उत्तरं भवति मृगेण इति। यतोहि अयं प्रश्नः अणत्वविधिसन्दर्भात् भवति। बहु विकल्पितप्रश्नाः भवितुम् अर्हन्ति। प्रत्येकम् अंशं परीक्षकः भवन्तः मापयितुम् इच्छन्ति। अग्रिमप्रश्नः पति पञ्चमी एकवचने किं भवति? पतिशब्दस्य पञ्चमी एकवचने किं भवति? पतेः, पत्युः, पत्युः, पत्युः। सम्यक् उत्तरं ये जानन्ति लिखन्तु कमेण्ट् बाक्स् मध्ये। पतिशब्दस्य पञ्चमी एकवचने किं भवति? पतिशब्दस्य पञ्चमी एकवचनं पत्युः। भवत्याः पत्युः नाम किम् इति भवति एव, अथवा भवत्याः पत्युः कोशात् धनम् आगच्छति वाक्यं भवति। अस्तु अग्रे गच्छामः अग्रिमं प्रश्नं प्रति। अल्पाक्षरं किं? प्रश्नः अस्ति अल्पाक्षरं किं? सूत्रं, भाष्यं, विवरणं, वृत्ति। ये सम्यक् उत्तरं जानन्ति लिखन्तु एव कमेण्ट् बाक्स् मध्ये। अल्पाक्षरं किं भवति? अल्पाक्षरं भवति सूत्रम्। अग्रिमप्रश्नः कस्य उच्चारणप्रयत्नः? यत् क वर्णः अस्ति तस्य उच्चारणप्रयत्नः, प्रयत्नार्थात् प्रचेष्टा इति वक्तुं शक्नुमः। कस्य उच्चारणप्रयत्नः स्पष्टः भवति? एतत् प्रश्नः भवति व्याकरणदर्पण इति पुस्तकम् अस्ति, तस्मात् एव अस्ति, वर्णसन्दर्भात्। अग्रिमप्रश्नः अधोलिखितेषु कुत्र स्वाभाविकं सत्वं भवति? भासते, षण्मासः, विषमः, कृष्णः। चत्वारि विकल्पाः सन्ति। स्वाभाविकं सत्त्वविधि कुत्र भवति? अत्र उत्तरद्वयं शुद्धं भवति। षण्मास पुनश्च भासते, एतद्द्वयम् उत्तरं शुद्धं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। इदं नपुंसकलिङ्गे द्विवचने किं भवति? इदम् इति एकं शब्दमस्ति, तस्य द्विवचने किं भवति? इदं शब्दस्य द्विवचने किं भवति? इमान्, इमानि, इमाः, अमूनि, इमानि। अत्र सम्यक् उत्तरं भवति इमानि इति। इमानि एव एतस्य सम्यक् उत्तरं भवति। इदम्, इमे, इमानि, पुनश्च द्वितीयविभक्ति तथैव इदम्, इमे, इमानि इति भवति। अग्रिमप्रश्नः चतुर्स्त्रीलिङ्गे द्वितीयायां किं भवति? चतुर्शब्दस्य द्वितीयविभक्तेः किं भवति इति रूपम् अत्र पृच्छति। चत्वारि, चतस्रः, चतुरः, चतुर्षु। चत्वारि विकल्पाः सन्ति। सम्यक् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। चतुर्शब्दस्य स्त्रीलिङ्गे द्वितीयायां भवति चतस्रः इति। अग्रिमप्रश्नः छद्मव्याकरणं भवति। एतत् किञ्चित् व्याकरणबहिस्थाः एव सन्ति, तथापि छद्मव्याकरणं भवति। व्यावहारिकव्याकरणं भवति छद्मव्याकरणं। व्याकरणं द्विविधम् अस्ति। एकं भवति तात्विकव्याकरणम्, अन्यम् एकं भवति व्यावहारिकव्याकरणं। व्यावहारिकव्याकरणस्य एव अपरं नाम भवति छद्मव्याकरणम् इति। अग्रे गच्छामः। अग्रिमं प्रश्नं प्रति गच्छामः। उच्चारितस्वरा, उच्चारितरूपा वाणी। या वाणी उच्चारिता भवति सा वाणी कीदृशी वाणी इति प्रश्नः अस्ति। अर्थात् मुखनिःसृतवाणी इति प्रश्नः एवम् अस्ति। उच्चारिता वाणी का? उच्चारिता वाणी भवति वैखरी इति। वाणी चतुर्विधा भवति। परा, पश्यन्ति, मध्यमा, वैखरी। परावाणी का भवति? परावाणी हृदयात् एव आगच्छति, एषा ब्रह्मवाणी इत्यपि वदन्ति। भगवतः कृते भवति। पश्यन्ति किञ्चित् परावाणीम् अग्रे आनयति। मध्यमा किं करोति? हृदयतः कण्ठपर्यन्तम् आनयति वाणी। अन्ते वैखरी मुखात् बहिरागच्छति। अतः वाणी चतुर्विधा अस्ति। वाणी सन्दर्भे अधिकाधिकवाक्यपद्यम् इति शास्त्रे लिखितमस्ति। वाक्यपद्यस्य रचनाकारः भवति भर्तृहरिः। शुद्धं पदं चिनोतु। अत्र णत्वविधिसन्दर्भात् प्रश्नः अस्ति। अपराह्नः, अपराह्णः, अपराह्नम्, अपराह्नानि। समुचित उत्तरं प्रायतः जानन्ति एव। प्रायः एतादृशः प्रश्नः टेट् एग्जाम् मध्ये भवति एव। अत्र समुचितविकल्पः भवति अपराह्नः इति। किम् अशुद्धं पदम् अस्ति? अत्र अशुद्धं पदं किम् अस्ति?
धूलिसात् आत्मसात् अग्निसात् भस्मसात् अशुद्धं पदं किम् अस्ति? अग्रिमः प्रश्नः अस्ति यद् शब्दस्य स्त्रीलिङ्गे षष्ठी बहुवचने किं भवति? यत् शब्दस्य षष्ठी बहुवचने यया याभ्यां यासां यस्यां। समुचितम् उत्तरं ये जानन्ति ते तु लिखन्तु एव कमेण्ट् बाक्स् मध्ये। अत्र यया भवति तृतीया विभक्ति, याभ्यामपि तृतीया चतुर्थी सर्वत्र आगच्छति, तृतीया चतुर्थी पंचमी, यासाम् एव अत्र षष्ठी विभक्ति बहुवचने भवति। यत् शब्दस्य षष्ठी बहुवचने यासाम्। अग्रिमं प्रश्नं प्रति गच्छामः। परिहि युक्तकारः शुद्धं निष्पन्नं रूपम्। परिष्कारः, परिकारः, परिष्कारः, परिष्कारः। सस्य षत्वविधि संदर्भात् प्रश्नः अस्ति। अत्र सम्यक् उत्तरं भवति परिष्कारः इति। यत्र मूर्धन्यस आगच्छति तदेव शुद्धं भवति। वयं सर्वे अपि स्मरणे स्थापयामः। परिष्कारशब्दपदा परिष्कारमध्ये व्यवहृतः स सर्वदा मूर्धन्यस एव भवति। अग्रिमः प्रश्नः। दृष्टः शिष्टं क्रुध्यति। दृष्टः शिष्टं क्रुध्यति। रेखाङ्कितपदस्थाने शुद्धपदं चिन्वतु। रेखाङ्कितशिष्टं अत्र शुद्धं पदं किं भवति? वयं सर्वे जानीमः एव क्रुद्ध धातुयोगे सर्वदा चतुर्थी विभक्ति भवति। अतः यस्मै क्रुध्यति कर्ता तत्रैव चतुर्थी विभक्ति। अतः अत्र कर्ता कस्मै क्रुध्यति? न शिष्टाय क्रुध्यति। अतः शिष्टपदे एव चतुर्थी भवति। शिष्टाय इति अत्र शुद्धं भवति। शिष्टेन शिष्टान्, शिष्टेन शिष्ट्यात् शिष्ट्याय एतेषु उत्तरं शुद्धं भवति शिष्टाय इति। अग्रिमः प्रश्नः। पितुः शब्दस्य द्वितीया बहुवचने किं भवति? पितुः शब्दस्य द्वितीया बहुवचने जानीमः। पितुः शब्द पिता पितरौ पितरः, तथैव पितरं पितरौ पितॄन् आगच्छति। पितृम् अत्र डबल रू आगच्छति। अतः अत्र सम्यक् विकल्प द्वितीय विकल्प भवति। बहु सम्यक् एव सर्वे उत्तराणि अत्र लिखन्ति अपि। अग्रिमः प्रश्नः। सन्धिविच्छेद संदर्भात् एव अस्ति। दधि प्लस आनय किं भवति? दधि प्लस आनय सन्धि निष्पन्नं रूपं। दधि आनय, दध्यानय, दधीनय, दधदानय। सम्यक् उत्तरं ये जानन्ति लिखन्तु एव अत्र कमेण्ट् मध्ये। प्रायः एतादृशः प्रश्नः टेट् परीक्षासु आगच्छति एव। दधि प्लस आनय दध्यानयः इति भवति। अग्रिमः प्रश्नः अस्ति। पदच्छेदः क्रियते। पदच्छेदः कुत्र भवति? सूत्रे, वार्तिके, भाष्ये, व्याख्याने। पदच्छेदः भवति। व्याख्याने पदच्छेदः सर्वदा भवति। अतः सम्यक् उत्तरम् अत्र भवति व्याख्याने इति। अग्रिमः प्रश्नः। शुद्धं वाक्यं चिन्वतु। अत्र विशेष्य विशेषणसन्दर्भात् एव अस्ति। जननी पूज्यास्पदा, जननी पूज्यास्पदां, जननी पूज्यास्पदा। प्रायः समानः विकल्पाः सर्वत्र सन्ति एव। अतः ये उत्तरं सम्यक् जानन्ति ते तु वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति जननी पूज्यास्पदा इत्येव अत्र शुद्धम् उत्तरं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। राम प्लस इन् शुद्धं निष्पन्नं रूपं। राम प्लस इन् अत्र शुद्धं पदं किं भवति? रामेण, रामेण, रामन, राम, रामेण इति। ये शुद्धम् उत्तरं जानन्ति ते तु वक्तुम् अर्हन्ति कमेण्ट् बाक्स् मध्ये। अयं प्रश्नः अपि OSSTT 2021 मध्ये आसीत् एव। प्रायः प्रश्नाः अपि तथैव सन्ति एव। ये प्रश्नाः प्रायतः OSSTT परीक्षासु आगच्छन्ति। राम प्लस इन् शुद्धं निष्पन्नरूपं किम्? अत्र शुद्धं रूपं भवति रामेण इति। अनत्वविधि संदर्भात् प्रश्नः अस्ति। अयं प्रश्नः वर्तते स्त्रीप्रत्ययात्। पाचकः स्त्रीप्रत्ययरूपं। पाचकशब्दस्य स्त्रीप्रत्यये किं भवति? पाचकाः, पाचकं, पाचिका, पाचिकाः। समुचित उत्तरं ये जानन्ति ते तु कमेण्ट् बाक्स् मध्ये लिखन्ति एव। पाचकशब्दस्य स्त्रीलिङ्गं रूपं भवति पाचिका इति। यदि पाचकः पुल्लिङ्गशब्दस्य बहुवचनं, पाचकं पुल्लिङ्गशब्दस्य द्विवचनं, पाचिकाः स्त्रीलिङ्गरूपस्य प्रथम अथवा द्वितीय बहुवचनं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। आ गम ल्यूट् प्रथमपुरुष एकवचने किं भवति? आ गम ल्यूट् प्रथमपुरुष एकवचने किं भवति? आगच्छति लट्लकारे, आगच्छेत्, आगच्छत्, आगमिष्यति। अत्र सम्यक् उत्तरं भवति। अत्यन्तं सरलः प्रश्नः वर्तते। धातुसन्दर्भात् अस्ति। आगमिष्यति इति अत्रैव सम्यक् उत्तरं शुद्धम् उत्तरं च भवति। अग्रिमः प्रश्नः अस्ति। शुद्धं वाक्यं चिन्वतु। शुद्धं वाक्यं चिन्वतु। माता पूज्याः, मातरः पूज्याः, माता पूज्या, मातरः पूज्यः।
ये सम्यक् उत्तरं जानन्ति तु अत्र वक्तुम् अर्हन्ति एव। अत्र शुद्धम् उत्तरं भवति तृतीयविकल्पः माता पूज्या। विशेष्य विशेषणसन्दर्भात् एव प्रश्नः आसीत्। क्रियान्वयी किं, क्रियान्वयी किं भवति? समासः, वाक्यं, पदं, कारकं। बहु सरलः प्रश्नः एव अस्ति। क्रियान्वयी किं भवति? क्रियान्वयी भवति कारकम् इति भवति। क्रियान्वयी कारकम्। अग्रिमः प्रश्नः, कस्मिंश्चित् सन्धिविच्छेदं, कस्मिंश्चित् सन्धिविच्छेदं करोतु। कस्मिन् युक्तचित्, कस्मात् युक्तचित्, कः युक्तचित्, कयोः युक्तचित्। सम्यक् उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। कस्मिंश्चित्, अत्र सरल उत्तरं भवति कस्मिन् युक्तचित् कस्मिंश्चित् इति। कस्माच्चित् कस्माच्चित् इति आगच्छति। कः युक्तचित् कश्चित् इति भवति। कयोः युक्तचित् कयोश्चित् इति भवति। अतः सम्यक् उत्तरं भवति कस्मिंश्चित् इति। अग्रिमः प्रश्नः अस्ति, तिङन्तपदं भवति। तिङन्तपदस्य प्रयोगः कुत्र भवति? क्रियापदं, पुनश्च कृदन्तपदं, समस्तपदं, तद्धितपदम् इति। ये सम्यक् उत्तरं जानन्ति तु वक्तुम् अर्हन्ति एव। क्रियापदम् इत्युक्ते तिङन्तपदं वै भवति। येषाम् अन्ते तिप्तसि एवम् आगच्छति एव तिङन्तपदाः सन्ति। अतः अत्र सम्यक् उत्तरं भवति तिङन्तपदं भवति क्रियापदम् इति। अग्रिमः प्रश्नः, घञ् प्रत्ययान्तशब्दः कः? अधोलिखितेषु कः घञ् प्रत्ययान्तशब्दः अस्ति? मुक्ति, अत्र तिन् प्रत्ययः अस्ति। पठनम्, अत्र ल्यूट् प्रत्ययः अस्ति। पठयुक्त ल्यूट् पठनं भवति। गत्वा, अत्र त्वा प्रत्ययः अस्ति। गम् युक्त त्वा गत्वा। अतः सम्यक् उत्तरम् अत्र भवति घञ् प्रत्ययस्य रोगः इति। रुज् प्लस् घञ् रोगः इति भवति। अग्रिमः प्रश्नः अस्ति, पठनकौशलसन्दर्भात् भ्रमवशात् एव अत्र अभवत्। मुखं भाषणं डेस् प्रमाणं। मुखं भाषणं डेस् प्रमाणं। चाणक्येन एव उक्तम् एतत् श्लोकं। मुखं प्रमाणं विद्या प्रमाणं। मुखं भाषणं विद्या प्रमाणम्। अतः मुखेन एव वयं ज्ञातुं पारयामः। यदा सः वदति तदा एव वयं ज्ञातुं पारयामः सः कियत् ज्ञानी अस्ति। अतः मुखं भाषणं विद्या प्रमाणम्। पित्रा सह पुत्रः गच्छति इत्यत्र रेखाङ्कितपदस्य सकारणविभक्तिं चिन्वतु। रेखाङ्कितपदस्य सकारणविभक्ति चिन्वतु इति अत्र कारकविभक्तिसन्दर्भात् प्रश्नः अस्ति। करणे तृतीया, हेतु तृतीया, अपवर्गे तृतीया, सहार्थे तृतीया। सरलः प्रश्नः एव अस्ति। अत्र संशयः नास्ति एव। सर्वे अत्र उत्तरं दातुम् अर्हन्ति। अत्र सरलम् उत्तरं भवति सहार्थे तृतीया। यतोहि अत्र सः इति पदस्य योजनम् अभवत्, अतः सहार्थे तृतीया भवति। अग्रिमः प्रश्नः, सारङ्गेण अस्य प्रासङ्गिक अर्थः कः? भ्रमणेन, चातकेन, पक्षिणा, हरिणे। उत्तरं ये जानन्ति ते तु वक्तुम् अर्हन्ति एव। एतस्य सम्यक् उत्तरं भवति हरिणेन इति। अग्रिमः प्रश्नः, राजेव। प्रश्नः अस्ति, राजेव सन्धिविच्छेदः करोतु। राजन्युक्त इव, राजन्युक्त इव, क्षणं, हाँ, राजन्युक्त इव, राजायुक्त इव, राज्ञायुक्त इव, राज्ञीयुक्त इव। ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति। प्रायः उक्तवन्तः अपि सम्यक् उत्तरं। राजेव अत्र सम्यक् उत्तरं भवति राजायुक्त इव, राजेव इति। परवर्ती प्रश्नः वर्तते, पुनः व्याकरणसन्धः नाम स्त्रीप्रत्ययसन्दर्भात् एव अस्ति। गच्छति या सा का, या गच्छति सा का। अत्र चत्वारः विकल्पाः सन्ति। गच्छत्, गच्छन्, गच्छन्ति, गच्छन्तीम् इति। अत्र यदापि वयं किं भवति शत्रुप्रत्ययान्तपदः आगच्छति तदा किं भवति? गच्छन् इति अस्ति चेत् तस्य परिवर्तनं भवति गच्छन्ति इति। अतः अत्र सम्यक् उत्तरं भवति गच्छन्ति। उपधा, उपधा इत्युक्ते किम्? अन्त्यवर्णः, अन्त्यस्वरः, आद्यः, अन्त्यात् वर्णात् पूर्वः वर्णः। वर्णवर्ण इति वारद्वयम् अभवत्। हाँ, इदानीं शुद्धताम् अस्ति। उपधा इत्युक्ते किं भवति? अन्त्यतात् वर्णात् पूर्ववर्णः भवति एव उपधा इति। अग्रिमं प्रश्नं प्रति गच्छामः। दशरथस्य कति पत्न्यः आसन्? पुनश्च स्त्रीप्रत्ययसन्दर्भात् प्रश्नः अस्ति। दशरथस्य कति पत्न्यः आसन्? त्रीणि, त्रय, तिस्रः, त्रयम्। अत्र त्रिशब्दस्य स्त्रीलिङ्गरूपं पृच्छति। स्त्रीप्रत्यय अर्थात् संख्यावाचकशब्दः वर्तते। संख्यावाचके त्रि इति शब्दस्य पुल्लिङ्गः भवति त्रयः, स्त्रीलिङ्गः भवति तिस्रः, अतः नपुंसकलिङ्गः भवति त्रीणि इति। त्रयमिति तु पूर्णवाचकसंख्या भवति।
अस्तु। अत्र दशरथस्य कति पत्न्यः आसन्? अर्थात् स्त्रीलिङ्गबहुवचने भवति, अतः तिस्रः इति अत्र शुद्धतां भवति। अग्रिमप्रश्नः अस्ति, पतिशब्दस्य तृतीय एकवचने किं भवति? यत् पतिशब्दः अस्ति तस्य तृतीय एकवचने किम् अस्ति? पतिना, पत्या, पत्ते, पत्युः इति भवति। ये सम्यक् उत्तरं जानन्ति तु लिखन्तु एव कमेण्ट् बाक्स् मध्ये, पतिशब्दस्य तृतीय एकवचनं रूपं किम्? अत्यन्तसरलाः प्रश्नाः सन्ति एव बहु। पतिशब्दस्य तृतीय एकवचनं भवति पत्या इति। अग्रिमप्रश्नः, पाठयुक्तशत्रुः किं भवति? पाठयुक्तशत्रुः किं भवति? बहुजनः अत्र तप्रत्यय इति कृतवन्तः, तप्रत्यय इति चिन्तयित्वा ते भिन्नम् इति अत्र लिखितवन्तः, अतः बहूनाम् अशुद्धताम् अत्र अभवत्। अवशिष्टं 20-21 वर्षे एव आसीत्। पाठयुक्तशत्रुः पठत् इति सिद्धं भवति। पाठयुक्तशत्रुः पठत् इति भवति। अग्रिमप्रश्नं प्रति गच्छामः। यथात् पठत् पुल्लिङ्गे पठन्, स्त्रीलिङ्गे पठन्ति, दीर्घैकार एव आगमिष्यति स्त्रीलिङ्गे। अग्रिमप्रश्नः अस्ति, इन्द्रस्य स्त्री एकपदेन उत्तरं लिखतु। इन्द्रस्य स्त्री का? ऐन्द्री, ऐन्द्रीम्, इन्द्राणी, सची। अत्र सम्यक् उत्तरं भवति इन्द्राणी इति। इन्द्रस्य पति इन्द्राणी इति जनाः वदन्ति। तथा कन्ये सन्धिविच्छेदं करोतु। ततः जुक्त आकन्य, तथा जुक्त आकन्य, तत् जुक्त आकन्य, तं जुक्त आकन्य। सम्यक् उत्तरं ये जानन्ति ते अत्र कमेण्ट् बाक्स् मध्ये अपि लिखन्तु। अन्तिमप्रश्नः वर्तते एतदेव, एषः अन्तिमप्रश्नः भवति। तदाकर्ण्य, तत् जुक्त आकर्ण्य, तदाकर्ण्य, एतदेव सिद्धं भवति। अतः एते एव केचन अत्यन्त विगतवर्षस्य OCTT परीक्षायाः एव महत्त्वपूर्णप्रश्नाः आसन् व्याकरणसन्दर्भात्। एतस्य किञ्चित् अभ्यासाय एव एतदहम् अत्र स्थापितवान्। पुनः मिलामः अग्रिमसमये, तत्र वयम् इतोपि अन्येषु विषयेषु चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।